श्रीगरुडकवचम् हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरु मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम् हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरु मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम् हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः
नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप्-छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप्-छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्।
अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा
पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप्-छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरु मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। ॐ
तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। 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 तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्।
तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्।
सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे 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 सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्।
विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्।